शयन्ति पुरुषम् हारान चन्द्रोज्वलः न स्नानम् न विलेपनम् न कुसुमम् नालंकृता मूर्ध्वजः वाण्येका समलंकरोति पुरुषम् या संस्कृता धार्यते क्षीयन्ते खलु भूषणानि सततम् वाग्भूषणम् भूषणम् अभिवादये अहमस्मि लता अत्र स्वागतं व्याहरामि भवतां सर्वेषां पुनरपि विशिष्टे संस्कृत साप्ताहिकी कार्यक्रमस्य अस्मिन् अभिनवे अंके यत्र संस्कृत जगतः नूतनान् नानाविध विचारान् प्रस्तोष्यन्ते सकल विद्या सम्पृक्ते अस्मिन् संस्कृत वाङ्मये आचार परिशोधकानि सुभाषितानि सन्ति समुपवर्णितानि अस्तु कार्यक्रमस्य प्रारम्भं सुभाषितेनैव कुर्मः सुभाषितं गायति नीतीश भारद्वाजः प्रियवाक्य प्रदानेन सर्वे तुष्यन्ति जन्तवः तस्मात् तदेव वक्तव्यम् वचने कादरेत्रता प्रिय वाक्य बोलने से सभी जीव संतुष्ट हो जाते हैं अतः प्रिय वचन ही बोलने चाहिए ऐसे वचन बोलने में दरिद्रता कैसी मित्राणि अग्रे सरामः प्रसंग प्रभागं प्रस्तौमः चलामस्तावत् नरेन्द्र दत्त सेमवालं प्रति प्रातः स्मरामि रघुनाथ मुखारविन्दम् मन्दस्मितम् मधुरभाषि विशालभालम् कर्णावलम्बिचलकुण्डलशोभिगण्डम् कर्णान्तदीर्घनयनम् नयनाभिरामम् नित्यम् भजामि रघुनाथकरारविन्दम् रक्षो गणाय भयदम् वरदम् निजेभ्यः यद्राजसंसदि विभज्य महेश चापम् सीताकरग्रहणमङ्गलमापसद्यः श्रोतृवृन्दाः इदानीं श्रूयन्ताम् साप्ताहिकी वार्ता भागम् अद्य साप्ताहिक्यो विविधाः देशीयाः वैदेशिक्यश्च वार्ताः प्रसारयति अस्मदीया सहयोगिनी डॉक्टर सुषमा कुमारी पूर्व राष्ट्रपति रामनाथ कोविन्दः नवदिल्ल्यां डॉक्टर भीमराव अम्बेडकर आधारित पुस्तकस्य विमोचनं कृतवान् प्रधानमन्त्री नरेन्द्र मोदी उज्बेकिस्तान देशे समरकन्द प्रान्ते शंघाई सहयोग संगठन नेतृणां द्वाविंशतितमे शिखरोपवेशने भागं गृहीतवान् असमराज्ये जनजातीय चाय श्रमिकाणां च मध्ये संकट समाधानाय शान्ति सन्धिपत्रमेकं टंकितमस्ति राष्ट्रिय परीक्षाभिकरणेन केन्द्रीय विश्वविद्यालयेषु स्नातक पाठ्यक्रम संयुक्त प्रवेश परीक्षायाः परिणामो घोषितः केन्द्रीय अन्वेषण अभिकरणेन पश्चिम बंगाल माध्यमिक शिक्षा मण्डलस्य पूर्वाध्यक्षः कल्याणमय गांगुलीं निगृहीतवान् केन्द्रीय मार्ग यातायात राजमन्त्रिणा नितिन गडकरिणा मध्यप्रदेशे राष्ट्रिय राजमार्ग परियोजनाः समुद्घाटिताः प्रशासनेन जम्मू कश्मीर राज्ये महाराजा हरिसिंह जयन्तीं सितम्बर त्रयोविंशतौ सार्वजनिक अवकाश रूपेण घोषितः श्रोतारः
अग्रिमे ज्ञान विज्ञानाख्ये साक्षात्कार क्रमे अद्य निज विचारान् उपस्थापयिष्यति महर्षि सान्दीपनी राष्ट्रिय वेद विद्या प्रतिष्ठानस्य सचिवः प्रोफेसर विरूपाक्ष जड्डी पालवर्यः। भवता सह संवादं साधयति सुनीलः जोशी। महर्षि बादरायण व्यास सम्मानेन सम्मानितः बहुभाषा कोविदः उज्जैनस्य महर्षि सान्दीपनी राष्ट्रिय वेद विद्या प्रतिष्ठानस्य च सचिवः प्रोफेसर विरूपाक्ष जड्डी पालवर्यः अद्य विराजते अस्माभिः सह आकाशवाण्याः कार्यक्रमे संस्कृत साप्ताहिकी इत्यत्र। आचार्य, अत्र भवतां हार्दं स्वागतं कार्यक्रमे अस्मिन्। अस्मदीय संस्कृत साप्ताहिकी निर्मातृ वृन्द पक्षतः आकाशवाणी श्रोतृ पक्षतश्च। अद्य भवतां पुरस्तात् अहम् उपस्थितः अस्मि। भवतां समेषां नमो वाकाः समर्प्यन्ते। आचार्य, महर्षिणा सान्दीपिन्या कथम् एकं महत् शिक्षण केन्द्रस्य स्थापना कृता पुरा काले, का च अस्ति तेषां शिष्य सम्पदा इति विषये अस्मिन् वयं स्मः ज्ञातुकामाः। सर्वप्रथमम्, महाभारत काले उज्जयिन्यां महर्षेः सान्दीपनेः प्रसिद्धं विद्याकेन्द्रमासीत्। तच्च विद्याकेन्द्रं पुराणन्यायमीमांसा धर्मशास्त्राङ्गमिश्रिताः वेदाः स्थानानि विद्यानां धर्मस्य च चतुर्दश इति निर्दिष्टानां चतुर्दश विद्यानाम् अथ च चतुष्षष्टिकलानां च प्रसिद्धं विद्याकेन्द्रमासीत्। तस्मिन् केन्द्रे सहस्रशः विद्यार्थिनः भारतस्य नानादिग्भ्यः समागत्य विद्याध्ययनं कुर्वन्ति स्म, कलानाम् अध्ययनं कुर्वन्ति स्म। तत्र एतादृशं प्रसिद्धं विद्याकेन्द्रम् इति सर्वत्र प्रथितमासीत्। भगवान् श्रीकृष्णः, तद्भ्राता बलरामः, तयोः मित्रं सुदामा च अस्मिन् गुरुकुले अध्ययनम् अकार्षुः। तस्य उल्लेखः भागवतपुराणस्य दशमे स्कन्धे इत्थम् उपलभ्यते। अथो गुरुकुले वासम् इच्छन्तौ उपजग्मतुः काश्यं सान्दीपनिं नाम ह्यवन्ति पुरवासिनम्। आचार्य, वर्तमाने समये महर्षि सान्दीपनी राष्ट्रिय वेद विद्या प्रतिष्ठानम् इति नामकं यत् संस्थानम् अस्ति प्रसिद्धम्, अस्य प्रतिष्ठानस्य कानि सन्ति मुख्योद्देश्यानि? एतादृश्याः वैदिक संस्कृत्याः प्रचारः प्रसारः सर्वत्र भवेत्। ग्रामे ग्रामे पुनः वेदस्य अध्ययनं सस्वराध्ययनं भवेत्। ग्रामे ग्रामे वेदस्य अर्थः मननीयः अस्ति। वेदेषु निहितः यः अर्थः अस्ति तादृशस्य वैज्ञानिकस्य अर्थस्य पुनः प्रचारः भवेत्। सङ्गच्छध्वं संवदध्वं संवो मनांसि जानताम् इति वेदस्य अर्थः सर्वत्र प्रचारपथं नेयः अस्ति। वेदे विद्यमानः शान्तिसन्देशः विश्वस्तरं प्रति अस्माभिः नेयः अस्ति। सः तदा एव साध्यः भवति यदि प्रतिग्रामम् अस्माभिः वेदगुरुकुलानि स्थाप्यन्ते, प्रतिमण्डलं गुरुकुलानि स्थाप्यन्ते, प्रतिराज्यं राष्ट्रियादर्शवेदविद्यालयस्वरूपः प्रसिद्धः वेदविद्यालयः स्थाप्यते, यस्मिन् वेदविद्यालये वेदविद्यया सह आधुनिकाः अपि विद्याविशेषाः अस्माभिः पाठ्यन्ते। तत्र परिष्कृतमनसः छात्राः यदि विश्वस्तरं प्रति गच्छन्ति तदानीं वस्तुतः वेदविद्यायाः प्रचारः प्रसारः भारतस्य गुरुत्वञ्च वर्धते इति अहं पुनः पुनः सम्प्रार्थये। आचार्य, यथा इतिहासकाराः सामाजिकाः कथयन्ति यत् वैदिकी संस्कृतिः अस्ति विश्वस्य पुरातनी अद्वितीया च संस्कृतिः, परञ्च अधुना वैदिक गुरुकुलानां विद्यार्जन केन्द्राणां संख्या न्यूनतरा भवति अस्माभिः दृश्यते च। अहं भवता ज्ञातुम् इच्छामि यत् केन प्रकारेण जनसमुदायं पुनः अस्याः वैदिकी शिक्षायाः महत्त्वेन सह योजयितुं शक्यते प्रतिदिनम्। अस्मिन् विषये किम् अस्ति भवतां मन्तव्यम्? एतादृश्याः वैदिक संस्कृत्याः प्रचारः प्रसारः सर्वत्र भवेत्। ग्रामे ग्रामे पुनः वेदस्य अध्ययनं सस्वराध्ययनं भवेत्। ग्रामे ग्रामे वेदस्य अर्थः मननीयः अस्ति। वेदेषु निहितः यः अर्थः अस्ति तादृशस्य वैज्ञानिकस्य अर्थस्य
पुनः प्रचारः भवेत्। संगच्छध्वं संवदध्वं संवो मनांसि जानताम् इति वेदस्य अर्थः सर्वत्र प्रचारपथं नेयः अस्ति। वेदे विद्यमानः शान्तिसन्देशः विश्वस्तरं प्रति अस्माभिः नेयः अस्ति। सः सदा एव साध्यः भवति यदि प्रतिग्रामं अस्माभिः वेदगुरुकुलानि स्थाप्यन्ते, प्रतिमण्डलं गुरुकुलानि स्थाप्यन्ते, प्रतिराज्यं राष्ट्रीय आदर्श वेद विद्यालय स्वरूपः प्रसिद्धः वेद विद्यालयः स्थाप्यते, यस्मिन् वेद विद्यालये वेद विद्यया सह आधुनिकाः अपि विद्याविशेषाः अस्माभिः पाठ्यन्ते। तत्र परिष्कृत मनसः छात्राः यदि विश्वस्तरं प्रति गच्छन्ति तदानीं वस्तुतः वेद विद्यायाः प्रचारः प्रसारः भारतस्य गुरुत्वञ्च वर्धते इति अहं पुनः पुनः सम्प्रार्थये। आचार्यो, वैदिक्याः संस्कृत्याः यन्निदर्शनं भवता प्रतिपादितं तेन वयं सर्वे जाताः लाभान्विताः, किञ्च अमुं महत्त्वं विज्ञाय विश्वम् आलोकयितुम् अस्माकं युवानः जिज्ञासवश्च भवतां प्रतिष्ठानेन सह अवश्यं भविष्यन्ति संयुक्ताः इति अहं मन्ये। अस्य संवादस्य कृते भवते अतिशयो धन्यवादः। नमो नमस्ते। आकाशवाण्याः संस्कृत साप्ताहिकी नामके कार्यक्रमे एषः अवसरः कल्पितः इति अहं महर्षि सान्दीपनि राष्ट्रिय वेद विद्या प्रतिष्ठानस्य पक्षतः आकाशवाण्याः अधिकारिणः प्रति मम धन्यवादान् आविष्करोमि। प्रणामाः, नमस्काराश्च। उपभोक्ताओं तक पहुंचने का सुलभ और सस्ता माध्यम है आकाशवाणी। आकाशवाणी के विभिन्न केंद्रों से कीजिए अपने उत्पादों और सेवाओं का प्रचार विज्ञापनों के माध्यम से। लोकल और राष्ट्रीय स्तर पर कीजिए अपने बिजनेस का विस्तार, क्योंकि आकाशवाणी में विज्ञापन बुकिंग हुई बहुत ही आसान। अब घर, दफ्तर या दुकान पर बैठे बैठे आप कर सकते हैं विज्ञापनों की बुकिंग। डायल कीजिए 870-001-4242। नंबर एक बार फिर नोट करें 870-001-4242। मित्राणि, अधिविश्वं संस्कृत ज्ञान लाभाय प्रत्यहनि प्रवर्तन्ते नव प्रयासाः। अग्रिमे संस्कृत दिग्दर्शन क्रमे तानेव अभिनव विचारान् अद्य अत्र प्रकाशयति डॉक्टर सुषमा कुमारी। वास्तु शास्त्रोक्त पदमंडलीय देवानाम् आधि दैविकम् रहस्यम् इति विषयाधारित व्याख्यानम् जूम इति साक्षात् प्रणालिकया विशिष्ट व्याख्यात्रेभ्यः प्रदत्तम्। सर्वाश्रमेषु श्रेष्ठः गृहस्थ आश्रम विषये संजाते वेदांग शास्त्रानुसारे विवाह संस्कारस्य महत्त्वम् उपयोगिता च इत्यस्मिन् विषये विशिष्ट वक्तृभ्यः व्याख्यानम् साक्षात् प्रणालिकया सुसम्पन्नम्। पञ्चदश दिवसात्मकीय संस्कृत सम्भाषण कक्षायाः संचालनम् दिल्ली प्रान्ते संस्कृत भारत्याः माता सुन्दरी महाविद्यालयोः च संयुक्त तत्वावधाने सितम्बर 29 दिनांकं यावत् प्रचलिष्यति। छात्राणाम् आन्तर्जालिक माध्यमेन वृत्ति प्रदानाय गुरुवासरे कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य SBI बैंक इत्यनयोः मध्ये सन्धि हस्ताक्षरम् सञ्जातम्। सन्धि हस्ताक्षरे SBI बैंकस्य शाखा प्राधिकारी कामेश्वर सिंह दरभंगा संस्कृत विश्वविद्यालयस्य कुलसचिवः प्रोफेसर सत्येन्द्र नारायण सिंहः, वित्त पदाधिकारी रतनलालः च आसन्। मित्राणि, साम्प्रतम् एकां शिक्षाप्रदां कथां श्रावयति डॉक्टर साधना शर्मा। बालाः, अद्य अहम् एकां कथां श्रावयामि। कथायाः शीर्षकः अस्ति सिंहः वृषभाश्च। एकदा त्रयः वृषभाः परस्परं मित्राणि आसन्। ते एकत्र मिलित्वा वसन्तः चरन्तः क्रीडन्तः आसन्। तस्मिन् क्षेत्रे एव एकः सिंहः अपि आसीत्। सः सिंहः बहुवारं वृषभाणाम् उपरि आक्रमणम् अकरोत्, किन्तु ते वृषभाः अपि मिलित्वा प्रत्याक्रमणं कुर्वन्ति स्म, येन सिंहः वारं वारं पलायनं करोति स्म। इदानीं सिंहः
एकम उपायम विचार्य एताः वार्ताः क्षेत्रे प्रसारितवान् यत् तेषु वृषभेषु एकः वृषभः अस्ति यः मित्रे वञ्चयति। अनेन वृषभस्य मनसि सन्देहः प्राविशत्। इदानीं तेषु वैमत्यं जातम्। इदानीं ते मिलित्वा वसनं चरणं क्रीडनं न कुर्वन्तः आसन्। ते पृथक् पृथक् जाताः। केषुचित् मासेषु पृथक् पृथक् जायमानान् वृषभान् मारयित्वा सिंहः खादितवान्। वस्तुतः बालाः ते पृथक् भूत्वा एव मृताः। अतः एकतायां बलम् अस्ति। श्रोतृवृन्दाः, इदानीम् एकं भारतं श्रेष्ठं भारतम् इति प्रभाग विशिष्टं प्रति चलामः, यत्र मुदिता वेतालः भाषात्रये पञ्चवाक्यानि उपस्थापयति। प्रथमं वाक्यमस्ति, अशोकस्तम्भः भारतस्य राष्ट्रिय चिह्नम् अस्ति। पहला वाक्य है, अशोकस्तम्भ भारत का राष्ट्रिय चिह्न है। मराठी में अशोकस्तम्भ भारताचे राष्ट्रिय चिह्न आहे। द्वितीयं वाक्यमस्ति, इदं चिह्नम् अशोकस्य सिंहस्तम्भस्य अनुकृतिः वर्तते। दूसरा वाक्य है, यह चिन्ह अशोक के सिंह स्तंभ की अनुकृति है। मराठी में हे चिन्ह अशोकाच्या सिंह स्तंभाची अनुकृति आहे। तृतीयं वाक्यमस्ति, अशोकस्य सिंह स्तंभः सारनाथ स्थिते संग्रहालये सुरक्षितः अस्ति। तीसरा वाक्य है, अशोक स्तंभ सारनाथ स्थित संग्रहालय में सुरक्षित है। मराठी में अशोकाचा सिंह स्तंभ सारनाथ येथील संग्रहालयात सुरक्षित ठेवलेला आहे। चतुर्थं वाक्यमस्ति, मूल स्तंभस्य शीर्षे चत्वारः सिंहाः सन्ति। चौथा वाक्य है, मूल स्तंभ के शीर्ष पर चार सिंह है। मराठी में मूल स्तंभाच्या शीर्ष भागावर चार सिंह आहेत। पंचमं वाक्यमस्ति, मुंडकोपनिषदः सत्यमेव जयते वाक्यम अपि अत्र लिखितम् अस्ति। पांचवा वाक्य है, मुंडकोपनिषद का सत्यमेव जयते वाक्य भी यहाँ लिखा गया है। मराठी में मुंडकोपनिषद चे सत्यमेव जयते हे वाक्य पण इथे लिहिलेले आहे। धन्यवाद। श्रोतारः, साम्प्रतम् आन्वीक्षिकी प्रभागान्तर्गतम् प्रवर्तमाने सप्ताहे घटिताः इतिहासगताः घटनाः श्रूयन्ताम्। सेप्टेम्बर् मासस्य पञ्चमे दिनाङ्के आसीत् सुप्रसिद्धस्य शिक्षाविदः राष्ट्रपतिचरस्य विदुषः सर्वपल्ली डॉक्टर राधाकृष्णस्य जन्मदिवसः। अयं दिवसः देशे शिक्षकदिवसत्वेन अपि परिपाल्यते। मासस्यास्य सप्तमे दिनाङ्के आसीत् प्रख्यातस्य संस्कृतविदुषः दार्शनिकस्य च पण्डित गोपीनाथ कविराजस्य जन्मदिवसः। अस्य मासस्य अष्टमे दिनाङ्के आसीत् विलक्षणस्य संगीतकारस्य गायकश्रेष्ठस्य भूपेन हजारिकावर्यस्य जन्मदिवसः। संस्कृत साप्ताहिकीति कार्यक्रमस्य विषये भवताम् स्नेहानुराग संवलिता प्रतिक्रिया प्रेषण परम्परा इयम् अस्माभिः सततम् इष्यते। तदर्थम् ईमेल संकेतोऽस्ति संस्कृत साप्ताहिकी sanskritsaaptaahikee@gmail.com। संस्कृत जगत सम्बद्धैः विभिन्न क्रियाकलापैः संवलितः सहृदयानां मनोविनोदकरः विशिष्ट कार्यक्रमः संस्कृत साप्ताहिकी सम्प्रति आकाशवाण्याः FM गोल्ड प्रवाहिकातः प्रति शनिवासरं पूर्वाह्णे 20:01 प्रसार्यते। अस्यैव पुनः प्रसारणं तदग्रिमे प्रतिरविवासरे अपि तस्मिन्नेव काले श्रोतृभिः कर्णरसायनी कर्तुं शक्ष्यते। अधुना विरमामः। अग्रिमे सप्ताहे नवमेकमङ्कमादाय पुनरागमिष्यामः। तावत् नमो नमः।